नमस्ते प्रिय प्रेक्षकाः। अत्र सारावली नाम ग्रन्थात् समुद्धृतः योगप्रकरणविषयः एव अहं चर्चां करोमि। कल्याणवर्मा सविशदं स्वग्रन्थे ससूक्ष्मं प्रतिपादितवान् सर्वेपि योगाः। अत्र अस्मिन् अध्याये एकोनविंशतितम अध्याये सप्ततम श्लोकः अहमत्र पठामि। योगेऽस्मिन् जातः नरः कीदृशः भवति इति आचार्यः ससूक्ष्मं विशदीकरोति। अत्र योगेऽस्मिन् षड्ग्रहाः एव अन्तर्भवन्ति। अर्थात् षड्ग्रहेषु चत्वारः शुभग्रहाः, द्वौ पापग्रहौ च अन्तर्भवन्ति। पापग्रहेषु कुज शनि, शुभग्रहेषु चन्द्र बुध गुरु शुक्रश्च आगच्छन्ति। अतः योगेऽस्मिन् जातः नरः कीदृशः भवति इति आचार्यः ससूक्ष्मं विशदीकरोति। प्रथमम् अहं श्लोकमिमं पठामि। नित्यं शुचिः प्रतापी बहुयुवतिरतः नृपप्रियो मन्त्री धनसुधसौभाग्ययुतः कुजार्किसितचन्द्रबुधजीवैः। अतः श्लोकस्य सारांशः च भवन्तः शृण्वन्तु। योगेऽस्मिन् जातः नरः नित्यं शुचिः भवति। शुच्यते अनेन इति शुचि। स्वयं जनः सदा शुचिः भवति। अस्य शुचित्वबोधमस्ति। स्वस्य शरीरस्य परिपालने सः बद्धश्रद्धः भवति इति अर्थः। पुनः सः प्रतापी भवति। प्रतापः अस्य अस्ति इति प्रतापी। सः प्रतापवान् नरः भवति इति अर्थः। पुनः बहुयुवतिरतः भवति। बहुभिः युवतिभिः रतः भवति। सः युवतिषु आसक्तः भवति इत्यर्थः। पुनः सः नृपप्रियः भवति। नृपस्य प्रियः भवति। सः राजवल्लभः भवति इत्यर्थः। मन्त्री च भवति। मन्त्रेते इति मन्त्री। सः उपदेशं ददाति। उपदेशं मन्त्रयते इत्यर्थः। पुनः सः धनसुखसौभाग्ययुतः भवति। सः धनेन सुखेन सौभाग्येन च युतः भवति इत्यर्थः। अतः योगेऽस्मिन् जातः नरः भाग्यवान् भवति। सुशीलयोगः एव भवति। समीचीनयोगः भवति। धन्यवादः।